इदानीं इदानीन्तनकाले बालकाः अपि योगाभ्यासं कुर्वन्ति किल क्रीडाङ्गणं न गच्छन्ति न क्रीडन्ति किन्तु मातापितरौ दृष्ट्वा योगाभ्यासं कुर्वन्ति बालकाः किमर्थं बालकाः योगाभ्यासं कुर्वन्ति आरोग्यार्थं बालकाः योगाभ्यासं कुर्वन्ति आरोग्यार्थं ज्येष्ठाः भ्रमणं कुर्वन्ति किल किमर्थं आरोग्यार्थं ज्येष्ठाः भ्रमणं कुर्वन्ति जनाः विदेशं गच्छन्ति धनसम्पादनार्थं विदेशं गच्छन्ति किमर्थं विदेशं गच्छन्ति जनाः धनसम्पादनार्थं विदेशं गच्छन्ति काशीनगरं जनाः काशीनगरं गच्छन्ति गङ्गानद्यां स्नानं कुर्वन्ति किमर्थं पुण्यार्थं पुण्यार्थं जनाः काशीनगरं गच्छन्ति किमर्थं वयं संस्कृतं पठामः ज्ञानार्थं संस्कृतं पठामः पुण्यसम्पादनार्थं वयं काशीनगरं गच्छामः पापनिवारणार्थं वयं काशीनगरं गच्छामः अथवा गङ्गास्नानं कुर्मः किमर्थं विदेशं किमर्थं विदेशं गच्छन्ति धनसम्पादनार्थं विदेशं गच्छन्ति बालकाः किमर्थं विद्यालयं गच्छन्ति पठनार्थं बालकाः विद्यालयं गच्छन्ति इति वयं चिन्तयामः ते किमर्थं गच्छन्ति क्रीडनार्थं गच्छन्ति भाषणार्थं ते विद्यालयं गच्छन्ति किमर्थं किमर्थं प्रातःकाले जनाः ध्यानं कुर्वन्ति मनश्शान्त्यर्थं ध्यानं कुर्वन्ति भजनं कुर्वन्ति किमर्थं जनाः भजनं कुर्वन्ति आनन्दार्थं भजनं कुर्वन्ति पिबन्ति औषधं किमर्थं पिबन्ति जनाः आरोग्यार्थं ज्वरनिवारणार्थं औषधं पिबन्ति शान्त्यर्थम् उत्तमं किमर्थं मन्दिरं गच्छति सा शान्त्यर्थं मन्दिरं गच्छति किमर्थम् किमर्थं किमर्थं प्रयुज्य किमपि भवन्तः पृच्छन्तु मां किमर्थं पृच्छति न पृच्छामि किमर्थं वयं भोजनं खादामः वयं जानीमः किमर्थं वयं भोजनं खादामः इति सा पृच्छति उत्तमं किमर्थं प्रयुज्य किमपि प्रश्नमस्ति प्रातःकाले बालकः किमर्थं पठति उत्तमं परीक्षार्थं पठति किमर्थं वयम् अत्र आगच्छामः उत्तमं किमर्थं प्रयुज्य किमपि पृच्छन्तु प्रश्नम् किमर्थं बालकः नद्यां तरति नर्तनं कुर्वन्ति किमर्थं संस्कृतं किमर्थं संस्कृतं वयं पठामः किमर्थं संस्कृतं पठनार्थम् अत्र आगच्छामः किमर्थं वयम् आगच्छामः संस्कृतपठनार्थम् आगच्छामः बालकः पयोहिमं खादति किमर्थं खादति सन्तोषार्थं खादति सन्तोषार्थं बालकाः खादन्ति किमर्थं किमर्थं जनाः दानं ददति किमर्थं दानं ददति पुण्यं प्राप्तुं पुण्यार्थं
ददति पुण्यक्षेत्रं कुत्रापि गच्छति तत्र दानं ददति किमर्थं पुण्यसम्पादनार्थम् अथवा पुण्यार्थम् अथवा पापनिवारणार्थं तादृशं भवति एव पापनिवारणार्थमपि दानं भवति दानं ददति किमर्थं किमर्थं भिक्षुकः भिक्षाटनं करोति साधनार्थम् अथवा भोजनार्थं भिक्षाटनं देशरक्षणं करोति किमर्थं सैनिकः देशरक्षणं करोति उत्तमं किमर्थं यानपेटिकां भवति नयति उत्तमं किमर्थं यदा प्रयाणसमये वयं स्वीकुर्मः किल बृहत् पेटिका यानपेटिकां किमर्थं नयति किमर्थं पुण्यसम्पादनार्थं पापनिवारणार्थं पठनार्थं ज्ञानार्थम् आरोग्यार्थं शान्त्यर्थं रक्षणार्थं उदरपोषणार्थम् एव वयं सर्वे कार्यालये कार्यं कुर्मः किमर्थं प्रश्नः तु किमर्थं